LP section chess number 113. प्रवदन्ति पंडिताः एकमप्यास्तिदसम्य उभयोरिन्दते बलं एक्सागे प्राप्यते स्थानं तद्योगैरभिगम्यते एकं साङ्ख्यं च योगं च पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगदः योगयुक्तो मुनिर्ब्रह्मा नचिरेणातिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वविद् पश्यन् शृण्वन् स्पृशन् गृह्णन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलभन् विसृजन् जिघ्रन् उन्मिषन्निविशन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा पशुद्धये